नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं षट्षष्टितमः सर्गः। औचित्यप्रबोधनं तं तथा शोकसन्तप्तं विलपन्तमनाथवद् मोहेन महताविष्टं परिद्यूनमचेतसं। ततः सौमित्रिराश्वास्य मुहूर्तादिव लक्ष्मणः रामं सम्बोधयामास चरणौ चाभिपीडयन्। महता तपसा राम महता चापि कर्मणा राज्ञा दशरथेनासि लब्धो मृतमिवामरैः। तव चैव गुणैर्बद्धः त्वद्वियोगान्महीपतिः राजा देवत्वमापन्नः भरतस्य यथा श्रुतं। स्पृशन्त्यनिलवद्राजन् क्षणेन न भवन्ति च आश्वसिहि नरश्रेष्ठ प्राणिनः कस्य नापदः। यदि दुःखमिदं प्राप्तं काकुत्स्थ न सहिष्यसे प्राकृतचाल्बसत्वच्च इतरः कः सहिष्यते। दुःखितो हि भवान् लोकान् तेजसा यदि तक्ष्यते। आर्ता प्रजा नरौ व्याघ्र क्वनु यास्यन्ति निर्वृतिं। लोकस्वभाव एवैषः ययादिर्नकुशात्मजः गतशक्रेण सालोक्यम् अनयस्तं समस्पृशद्। महर्षिर्यो वसिष्ठस्तु यः पितुर्न पुरोहितः अह्ना पुत्रशतं जज्ञे तथैवास्य पुनर्हतं। याचेयं जगतां माता देवी लोकनमस्कृता अस्या च चलनं भूमेः दृश्यते कोसलेश्वर। यौ धर्मौ जगतां नेत्रौ यत्र सर्वं प्रतिष्ठितम् आदित्यचन्द्रौ ग्रहणम् अभ्युपेदौ महाबलं। सुमहान्त्यपि भूतानि देवाच पुरुषर्षभ न दैवस्य प्रमुञ्चन्ति सर्वभूतानि देहिनः। शक्रादिष्वपि देवेषु वर्तमानौ नयानयौ श्रूयेते नरशार्दूल न त्वं व्यतितुमर्हसि। नष्टायामपि वैदेह्यां हृतायामपि राघव शोचितुं नार्हसे वीर यथान्यप्राकृतस्तथा। त्वद्विता न हि शोचन्ति सततं सत्यदर्शिनः सुमहस्वविकृच्छ्रेषु रामानिर्विन्नदर्शनाः। तत्त्वतो हि नरश्रेष्ठ बुद्ध्या समनुचिन्तय बुद्ध्या युक्ता महाप्राज्ञाः विजानन्ति शुभाशुभे अदृष्टगुणदोषाणाम् अध्रुवाणां च कर्मणां नान्तरेण क्रियां तेषां फलमिष्टं प्रवर्तते। त्वमेव हि पुरा राम मामेवं बहुशोऽन्वशाः अनुशिष्याद्धिको नु त्वम् अपि साक्षात् बृहस्पतिः। बुद्धिच्यते महाप्राज्ञ देवैरपि दुरन्वयां शोकेनाभिप्रसुप्तं ते ज्ञानं सम्बोधयाम्यहम्। दिव्यं च मानुषं च त्वम् आत्मनश्च पराक्रमम् इक्ष्वाकु वृषभावेक्ष्य यतस्वद्विषतां वदे। किं ते सर्वविनाशेन कृतेन पुरुषर्षभ तमेव त्वं रिपुं पापं विज्ञायोद्धर्तुमर्हसि। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे औचित्यप्रबोधनं नाम षट्षष्टितमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।